चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियन्देवीमुपह्वये श्रीर्मादेवी जुषता तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां त्वां रमे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा न दन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमां देवसखः कीर्तिश्च वनिनासः प्रादुर्बोधोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुद्धिपादामलान्येषां लक्ष्मीर्नाशयाम्यहं मभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान्दरादर्शां नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां